सुन्दरं रमणीयगात्रं सुरेन्द्रनाथं सुरपूजिताङ्घ्रिं श्रीवेङ्कटेशं शरणं प्रपद्ये। प्रपद्येतं गिरिं प्रायः श्रीनिवासानुकम्पयां इक्षुषारस्रवं चैव तन्मूर्त्या शर्करायितं समस्तजननीं वन्दे चैतन्यस्तन्यदायिनीं श्रेयसीं श्रीनिवासस्य करुणामिव रूपिणीं। అందరూ ఒకసారి భగవద్ ధ్యానం చేసుకోండి. అలమైన మంగవరద గోవింద గో. ప్రాణాయామ విధానం తెలిసిన వారైతే ప్రాణాయామం చేసుకోండి. మగవాళ్ళు, ఆడవాళ్ళు మగవాళ్ళని తగిలితే చాలు. తెలియని వాళ్ళు గాలిని ఒక 3 సార్లు బాగా పీల్చి వదిలేయండి. మనసును ప్రశాంతంగా ఉంచుకొని సంకల్పం చేసుకోండి. సంకల్ప విధానం ప్రాణాయామం చేసిన తర్వాత సంకల్ప విధానం తెలిసిన వాళ్ళు సంకల్ప విధానంలో కూర్చోండి. మాతో పాటు చెప్పగలిగితే చెప్పండి, లేదా స్మరించుకోండి చాలు. మీ యొక్క తల్లిదండ్రులకు, గురువులకు, కులదైవానికి, ఇష్టదైవానికి, అలమేలుమంగా సమేతుడైనటువంటి వెంకటేశ్వర స్వామి వారికి ఒకసారి బాగా నమస్కారం చేసుకోండి, ధ్యానం చేసుకోండి. వందే లక్ష్మీపతిం దేవం శంఖచక్రగదాధరం విద్యామూర్తిం హయగ్రీవం శబ్దార్థజ్ఞానలబ్ధయే అమృతాత్మాతమేఘావం అమృతాహరణం విభుం పాంచరాత్రాగమాచార్యం వందే వైకుంఠభూపరిం విశ్వక్సేనం దదాదార్క్షం భరద్వాజగం కపింజలం వశిష్ఠాదిమునీన్ వందే పాంచరాత్ర ప్రవర్తకాన్. అస్మద్గురుభ్యో నమః, అస్మత్పరమగురుభ్యో నమః, అస్మత్సర్వగురుభ్యో నమః, అస్మత్పరమేష్టిగురుభ్యో నమః. గురుభ్యశ్చ తద్గురుభ్యశ్చ నమో వాకమదీమహే వృణీమహే చ తత్రాద్యౌ జంపదీ జగదాంపదీ. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వముఖ్యోపశాంతయే. యస్యద్విరదవక్త్రాద్యాః పారిషద్యా పరశతం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనం తమాశ్రయే. గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య విష్ణోరాజ్ఞయ ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్తే శ్రీ శ్వేతవరాహకల్పే వైవస్వతమన్వంతరే అష్టావింశతమే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోర్దక్షిణదిగ్భాగే కృష్ణాకావేర్యోర్మధ్యదేశే ఆదివరాహక్షేత్రే సువర్ణముఖరీ ఉత్తరదిగ్భాగే పద్మసరోవరీ తీర్థసమీపే శుకపురి అగ్రహారే అస్మిన్ వర్తమానే వ్యవహారిక చాంద్రమాణేన ప్రభవాది షష్ఠి విజయాభ్యుదయనామ సంవత్సరాణామధ్యే మంగళకర శోభకృతనామ సంవత్సరే ఉత్తరాయణే శిశిర ఋతు మాఘమాసే శుక్లపక్షే అష్టమ్యాం శుభరిరౌ వాసరాః స్థిరవాసరయుక్తాయాం కృత్తికా నక్షత్రయుక్తాయాం శ్రీ విష్ణుయోగ శ్రీ విష్ణుకరణ శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభదిథౌ అస్య యజమానస్య గోత్రోద్భవస్య. అందరూ మీ యొక్క గోత్రము, మీ పేరు, మీ తల్లిదండ్రుల పేర్లు, మీ పేర్లు, మీ భార్య పిల్లల పేర్లన్నీ కూడా ఒక్కసారి స్మరించుకోండి, సంకల్పం చేసుకోండి. எல்லாரும் உங்கள் பேரு, நட்சத்திரம், கோத்திரம், உங்கள் ஆற்றுல இருக்கிறவா பெரியவா பேர், உங்கள் பேர் எல்லாமே ஸ்மரணம் பண்ணிக்கோங்க. சொல்ல முடிஞ்சா சொல்லுங்கோ. மம க்ஷேம ஸ்தைரிய தைரிய வீரிய விஜய அபய ஆயு ஆரோக்கிய ஐஸ்வர்ய அபிவிருத்தியர்த்தம் ధర్మ అర్థ కామ మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం ధన। कनक वस्तु वाहन अभिवृद्ध्यर्थं प्राप्तित लक्ष्मी चिरकाल संरक्षणार्थं अप्राप्तित लक्ष्मी प्राप्त्यर्थं श्री महालक्ष्म्याः परिपूर्ण कृपाकटाक्ष సిద్ధ్యర్థం విశేషతః మీరు ఈ కళ్యాణోత్సవం దేనికోసమైతే సంకల్పించి చేస్తున్నారో ఆ యొక్క కోరికను ఒకసారి స్వామి అమ్మవార్లకు విన్నవించుకోండి. நீங்கள் எதனால் இந்த கல்யாணோற்சவத்தை பண்ணுறீங்களோ அந்த சங்கல்பத்தை ஒரு வாட்டி தாயாருக்கு விஜ்ஞாபனம் பண்ணிக்கோங்க. जिस कामना के लिए आप ये कल्याणोत्सव कर रही है उस कामना को एक बार स्मरण कीजिए, माताजी को विज्ञापन कीजिए। చెప్పండి, మమ మనోభీష్ట ఫల సిద్ధ్యర్థం ఆధ్యాత్మిక ఆదిదైవిక ఆదిభౌతిక తాపత్రయ నివారణ అర్థం శ్రీ అలమేల్మంగ సమేత శ్రీనివాస నిత్య కళ్యాణ మహోత్సవం ఆచార్య అనేన సహాయేన కారయిష్యే. ఒకసారి అందరూ స్వామి అమ్మవారికి ప్రార్థన చేసుకోండి. అలమేలుమంగ వరద గోవిందాకు. ఒక గంట సేపు అమ్మవారి యొక్క కళ్యాణోత్సవ కైంకర్యం జరపబడుతుంది. మీరందరూ భక్తి శ్రద్ధలతో లౌకికమైనటువంటి విషయాలను పక్కన పెట్టి భగవంతుడిపైన ధ్యానం పెట్టి మీ యొక్క కోరికలను లోకక్షేమాన్ని కాంక్షిస్తూ అమ్మవారి సేవలో పాల్గొనండి. నమో వెంకటేశాయ. భగవతో బలేన భగవతో Sandra Karuna Pahi Alamel. जातवेद पवित्रवते पवित्रेण पुनाहिमा दीद्यते अग्ने क्रत्वा क्रतो गम्रणो यत्ते पवित्रमर्षि अग्ने विदधमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्यागात् यस्यै बह्वे सनवा वेदपृष्ठाः वयस्यामोदयोरयीणां वैश्वानररश्मभिर्मापनादो प्राणेन निरामयो भोः पृथिवी वैशापयोभे तदावरे यज्ञे मा पुनीतां देवमन्मभे अग्ने रक्षये पुनाहिमा तेन देवा अपुनत तेनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे शपावमानेरध्येति सर्वकंसबोधमश्नाति सदितं मातरिश्वना पावमानेर्यो अध्येति सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं पावमाने स्वस्ययनेः सुदुःखाहि वयस्वतेः ब्रह्मगोरसः ब्राह्मणे समृदकं हितं पावमाने दिशन्तुनः इमं लोकमधोमं कामान् समर्थयन्तुनः देवैर्देवैः समाभृताः पावमाने स्वस्ययनेः सुदुःखाहि घृतश्च्युतः ब्राह्मणे समृदकं हितं तेन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा राजापत्यं पवित्रं सदाद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सोमा पुनादो सोमस्वस्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदामोर्जयन्तु पुनादो भोद्भवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं भेषजं षण्मास्तद्विपदे सञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। वन्नदति भवति तस्मात् मनुष्याः सर्वां वाचं वदन्ति आग्नेयं कृष्णग्रीवमिति कृष्णग्रीवं येति लभेत सौम्यं पभ्रं जोगामयावीति जोग आमयावी अग्निं वै एतस्य शरीरं गच्छति सोमं रसः यस्य जोग आमयति अग्नेः शरीरं निष्क्रीणाति निः क्रीणाति सोमात् रसम् उत यदि इता सुरिदित भवति जीवति एव सौम्यं बभ्रं येति लभेत आग्नेयं कृष्णग्रीवमिति कृष्णग्रीवं प्रजाकाम इति प्रजाकामः सोमः वै रेतोधा इति रेतः। अग्निः प्रजानामिति प्रजानां प्रजनयितेति प्रजनयिता सोमः एव अस्मै रेतः दधाति प्रजामिति प्रजां प्रेते जनयति विन्दते प्रजामिति प्रजाम् आग्नेयं कृष्णग्रीवमिति कृष्ण केति लभेदा सौम्यं बभ्रं यः ब्राह्मणः विद्याम् अनोच्येत्यनो उच्य न विरोचेतेति विरोचेता यत् आग्नेयः भवति तेजः एव अस्मिन् तेन दधाति यत् सौम्यः ब्रह्म वर्चसं तेन कृष्णग्रीवैरि कृष्णग्रीवः आग्नेयः भवति एव अस्मात् अवेदि अन्ते श्वेतः एव अस्मिन् दधाति बभ्रः सौम्यः भवति ब्रह्मवर्चसमिति ब्रह्मवर्चसम् एव अस्मिन् त्विषिं दधाति आग्नेयं कृष्णग्रीवमिति कृष्णग्रीवं एते लभेत सौम्यं बभ्रम् आग्नेयं कृष्णग्रीवमिति कृष्णग्रीवम् पुरोधायामिति पुरोधायां स्पर्धमानः आग्नेयः वै ब्राह्मणः अभितः सौम्यम् आग्नेयौ भवतः एव ब्रह्मणा उभयतः राष्ट्रं परिति गृह्णाति एकधेत्येकधा समावृङ्क्त इति समावृङ्क्ते पुरः एनं दधते देवासुरा इति देव असुराः एषु लोकेषु सा तं स्वायै देवतायै एते अलभता ततः वै सः मान लोकान् अभेते अजयते वैष्णवं वामनं येति लभेत स्वर्धमानः विष्णुः एव भूत्वा इमान् लोकान् अभेते जयति विषम इति वि येति लभेत विषमा इति विषमाः इव हि इमे लोकाः समृद्ध्या इति समृद्ध्यै इन्द्राय मन्युमद इति मन्युमदे मनस्वते ललामं प्रासृङ्गं एति संग्राम इति संग्रामे संयत्त इति संयत्ते इन्द्रियेण वै मन्युना मनसा संग्रामं जयति इन्द्रं एव मन्युमन्तमिति मन्युमन्तं मनस्वन्तं स्वेन भागधेयेनेति भागधेयेन वेति धावति सः एव अस्मिन् इन्द्रियं मन्युं मनः दधाति जयति तं संग्राममिति संग्रामम् इन्द्राय मरुत्वते वृष्णिसख्यमिति वृष्णिसख्यं ग्रामकाम इति ग्रामकामः इन्द्रं एव मरुत्वन्तं स्वेन भागधेयेनेति ध्येयेन उपेति धावति सः एव अस्मै स जातानिति स जातान् प्रेति यच्छति ग्रामे एव भवति यद् ऋषभः तेन यद् वृष्णिः तेन मारुतः समृद्ध्या इति समृद्ध्यै पश्चात् वृष्णिसख्थ इति वृष्णिसख्थः पश्चादन्ववसायिनीमिति पश्चात् अन्ववसायिनीम् एव विषं करोति सौम्यं बभ्रं यदि लभेत अन्नकाम इत्यन्नकामः सौम्यं वै अन्नं सोमं एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति एव अस्मै अन्नं प्रेति यच्छति अन्नाद इत्यन्नादः एव भवति बभ्रुः भवति एतत् वै अन्नस्य रूपं समृद्ध्या इति समृद्ध्यै सौम्यं बभ्रं एति लभेत यम् अलं राज्याय सन्तं राज्यं न मे एते सौम्यं वै राज्यं सोमं एव स्वेन भागधेयेनेति भागधेयेन। धावति सः एव अस्मै राज्यं प्रेति यच्छति उपेति एनं राज्यं नमति बभ्रुः भवति एतत् वै सोमस्य रूपं समृद्ध्या इति समृद्ध्यै इन्द्राय वृत्रतुर इति वृत्रतुरे ललामं प्राशृङ्गम् यदि लभेत गता श्रीरिति गता श्रीः प्रतिष्ठा काम इति प्रतिष्ठा कामः पाप्मानम् एव वृत्रं तीर्त्वा प्रतिष्ठामिति प्रतिष्ठां गच्छति इन्द्राय अभिमातिघ्न इत्यभिमाति घ्ने ललामं प्राशृङ्गम् यदि लभेत यः पाप्मना गृहीतः स्यात् पाप्मा वै अभिमातिरित्यभि इन्द्रं एव अभिमाति हनमित्यभिमाति हनं स्वेन भागधेयेन उपेति धावति सः एव अस्मात् पाप्मानम् अभिमातिं प्रेति नुदते इन्द्राय वज्रिणे ललामं प्राशृङ्गम् यदि लभेत यम् अलं राज्याय सन्तं राज्यं न उपनमेदित्युप नमेत् इन्द्रं एव वज्रिणं स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै प्रेति यच्छति सः एनं वज्रः भूत्यै इन्धे उपेति एनं राज्यं नमति ललामः प्राशृङ्गः भवति एतद् वै वज्रस्य रूपं समृद्ध्या इति समृद्ध्यै असौ आदित्यः वीति अरोचत तस्मै देवाः प्रायश्चित्तम् ऐच्छन् तस्मै एतां ऋषभां यति अलभन्त रजम् अदधोः यः ब्रह्मवर्चसकाम इति ब्रह्मवर्चसकामः स्यात् तस्मै एतां दशऋषभामिति दशऋषभां यति लभेत अमुम् एव आदित्यं स्वेन भागधेयेनेति भागधेयेन उपेति सः एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसं दधाति ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति। प्रातः त्रीन् ललामान् एति लभेत ग्रीष्मे मध्यन्दिने त्रीन् सितिपृष्ठानिति सितिपृष्ठान् शरदि अपराह्न इत्यपराह्ने त्रीन् शिवारानिति सितिवारान् त्रीणि वै आदित्यस्य वसन्ता प्रातः ग्रीष्मे मध्यन्दिने शरदि अपराह्न इत्यपराह्ने यावन्ति एव तेजागुंसीतानि वृन्धे त्रयस्त्रय इति त्रयः त्रयः यदि लभ्यन्ते अभिपूर्वमित्यभिपूर्व एव अस्मिन् तेजः दधाति संवत्सरमिति संवत्सरं पर्यालभ्यन्त इति परि आलभ्यन्ते संवत्सर इति संवत्सरः वै ब्रह्मवर्चसस्येति ब्रह्मवर्चसस्य प्रदातेति प्रदाता संवत्सर इति संवत्सरः एव अस्मै ब्रह्मवर्चसमिति ब्रह्मवर्चसं प्रेति यच्छति ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति संवत्सरस्येति संवत्सरस्य परस्तात् प्राजापत्यमिति प्राजा कद्रौ येति लभेत प्रजापतिरिति प्रजापतिः सर्वाः देवतासु एव बिभीयाद् दुश्चर्मेति दुःचर्मा भविष्यामि इति सोमापौष्णमिति सोमा पौष्णं श्यामं येति लभेत सौम्यः वै देवतया पुरुषः पशवः स्वया एव अस्मै देवतया पशुभिरिति पशुभिः त्वचं करोति न दुश्चर्मेति दुः भवति देवाः च वै यमः च अस्मिन्। अस्पर्धन्ता सह यमः देवानाम् इन्द्रियं वीर्यम् अयुवत तत् यमस्य ते देवाः अमन्यन्त यमः वै इदम् अभूत् यत् वयं स्मः इति प्रजापतिम् उपेति एतौ प्रजापतिरिति प्रजापतिः आत्मनः उक्षवसावित्युक्षवसौ निरिति अमित ते देवाः वैष्णावरुणीमिति वैष्णावरुणीं वसाम् एते अलभन्त ऐन्द्रम् उक्षाणं वरुणेन एव विष्णुना यज्ञेन प्रेति अनुदन्त ऐन्द्रेण एव अस्य इन्द्रियम् अवृञ्जत यः भ्रातृव्यवानिति भ्रातृव्यवान् स्यात् सः स्पर्धमानः वैष्णावरुणीमिति वैष्णावरुणीं वसाम् एते उक्षाणं वरुणेन एव भ्रातृव्यं ग्राहयित्वा विष्णुना यज्ञेन प्रेति ऐन्द्रेण एव अस्य इन्द्रियं वृङ्क्ते भवति आत्मना परेति अस्य भ्रातृव्यः भवति इन्द्रः वृत्रम् अहन्यतं वृत्रः हतः षोडशभिरिति षोडशभिः भोगैः असिनात् तस्य वृत्रस्य श्रीरषदः गावः उदिति आयन्ताः वैदेह्यः अभवन् तासां ऋषभः जघने अनो उदिति ऐते तं इन्द्रः अजायत सः अमन्यत यः वै इमम् आलभेतेत्या आलभेतमुच्चेत अस्मात् सः आग्नेयं कृष्णग्रीवमिति कृष्णग्रीवम् एति अलभत ऐन्द्रं ध्रुवं तस्य अग्निः एव स्वेन भागधेयेनेति भागधेयेन उपसृत इत्युपसृतः षोडशधा वृत्रस्य भोगान् अपीति अदहत् ऐन्द्रेण इन्द्रियम् आत्मन् अधत्त यः पाप्मना गृहीतः स्यात् सः आग्नेयं कृष्णग्रीवमिति कृष्णग्रीवम् एति लभेत ऐन्द्रं ऋषभम् अग्निः एव अस्य स्वेन भागधेयेनेति भागधेयेन उपसृत इत्युपसृतः पाप्मानम् अपीति ऐन्द्रेण इन्द्रियम् आत्मन् धत्ते मुच्यते पाप्मनः भवति एव द्यावा पृथिव्यां धेनुं एति जोगपरुद्ध इति जोग अपरुद्धः अनयोः अप्रतिष्ठित इत्यप्रतिष्ठितः अथ एषः जोग अपरुद्ध इत्यपरुद्धः पृथिवी इति द्यावा पृथिवी एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते इति एव एनं प्रतिष्ठामिति प्रतिष्ठां गमयतः प्रतीति एव तिष्ठति पर्यारिणी पर्यारी इव हि एतस्य राष्ट्रं यः जोगपरुद्ध इति जोग अपरुद्धः समृद्ध्या इति समृद्ध्यै वायव्यं वत्सं एति लभेत वायुः वै अनयोः वत्सः वै एतस्मै लोकाः अपशुष्का इत्यपशुष्काः विट् अपशुष्के त्यपशुष्का अथ एषः जोग अपरुद्ध इत्यपरुद्धः वायुम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव विषं प्रेति धावयति प्रेति अस्मै इमे लोकाः स्नुवन्ति विट् उपेति तिष्ठते इन्द्रः बलस्य बिलम् अपेति और्णोत् सः यः उत्तम इत्युत्तमः पशुः आसीत् तं पृष्ठं प्रतीति सङ्गृह्येति सङ्गृह्य उदिति अक्षितत् तं सहस्रं पशवः अनुउदिति। आयन् सः उन्नत इत्युन्नतः अभवत् यः पशुकाम इति पशुकामः स्यात् सः एतम् ऐन्द्रम् उन्नतमित्युन्नतम् इति लभेत इन्द्रम् एव स्वेन भागधेयेनेति भागधेयेन उपेति सः एव अस्मै पशून् प्रीति यच्छति पशुमान् इति पशुमान् एव भवति उन्नत इत्युन्नतः। लक्ष्मी यत् उन्नत इत्युन्नतः लक्ष्मीया एव पशून् अवेति रुन्धे यदा सहस्रं पशून् प्राप्नुयादिति प्राप्नुयात् अथ वैष्णवं वामनं यदि लभेत एतस्मिन् वै तत् सहस्रम् अधीति अस्मात् एषः वामनः समीषित इति सम् ईशितः पशुभ्य इति पशुभ्यः एव प्रजातेभ्य इति प्रजातेभ्यः प्रतिष्ठामिति प्रतिष्ठां दधाति कः अर्हति सहस्रं पशून् प्राप्तुमिति प्राप्तुम् इति अहोरात्राणीत्यः रात्राणि एव सम्पाद्येति सम्पाद्य इति लभेत पशवः वै अहोरात्राणि रात्राणि पशून् एव निधि प्रजातान् प्रतिष्ठामिति प्रतिष्ठां गमयति ओषधीभ्य इत्योषधीभ्यः वेहतौ इति लभेत प्रजाकाम इति प्रजाकामः ओषधयः वै एतम् प्रजाया इति प्रजायै परिति यः अलं प्रजाया इति प्रजायै सन् प्रजामिति प्रजां न ओषधया खलु वै एतस्यै सोतम् अपि घ्नन्ति या वेहत् ओषधीः एव स्वेन भागधेयेनेति भागधेयेन उपेति ताः एव अस्मै स्वात् योनेः प्रजामिति प्रजां प्रीति जनयन्ति विन्दते। Thank you. प्रजाम् आपः वै ओषधयः पुरुषः आपः एव अस्मै असतः सत् ददति तस्मात् आहुः यः च एवं वेद यः च न आपः तु वा असतः सत् ददति इति ऐन्द्रीं सूतवसामिति सूत येति लभेत भूतिकाम इति भूतिकामः अजातः वै एषः यः अलं भोच्यै सन् भूतिं न प्राप्नोति प्राप्नोति इन्द्रं खलु वै एषा सूत्वा वसा अभवत् इन्द्रम् एव स्वेन भागधेयेनेति भागधेयेन वेति धावति सा एव एनं भूतिं गमयति भवति यं सूत्वा वसा स्यात् तम् ऐन्द्रम् एव लभेत एतत् वा तत् इन्द्रियं साक्षादिति साक्षात् एव इन्द्रियम् अवेति रुन्धेः ऐन्द्राग्नमित्यैन्द्र अग्नं पुनरुत्सृष्टमिति पुनः उत्सृष्टं येति लभेत यः येति तृतीयात् पुरुषात् सोमं न पिबेत् विच्छिन्न इति विच्छिन्नः वै एतस्य सोमपीठ इति सोमपीठः यः ब्राह्मणः सन् येति तृतीयात् पुरुषात् सोमं न पिबेत् इति इन्द्र अग्नि एव स्वेन भागधेयेनेति भागधेयेन वेति धावति तौ एव अस्मै सोमपीठमिति सोमपीठं प्रेति यच्छतः उपेति येनं सोमपीठ इति सोमपीठः नमति यत् ऐन्द्रः भवति इन्द्रियं वै सोमपीठ इति सोमपीठः इन्द्रियम् एव सोमपीठमिति सोमपीठम् अवेति रुन्धेः यत् आग्नेयः भवति आग्नेयः वै ब्राह्मणः स्वाम् एव देवतां समिति तनोति पुनरुत्सृष्ट इति पुनः उत्सृष्टः भवति पुनरुत्सृष्ट इति पुनः उत्सृष्टः इव हि हेतस्य सोमपीठ इति सोमपीठः समृद्ध्या इति समृद्ध्यै ब्राह्मणस्पत्यमिति ब्राह्मणः पत्यं तु परं येति लभेत विचरन्नित्यभिचरन् ब्रह्मणः पतिम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति तस्मै एव येति मृच्छति ताजग आर्तिं येति रक्षति तु परः भवति क्षुरभवति क्षुराभवैः वै एषा लक्ष्मी यत् तु परः समृद्ध्या इति समृद्ध्यैः स्व्यः योगः भवति वज्रः वै स्व्यः वज्रः एव अस्मै प्रेरि हरति शरमयमिति शरामयं बर्हिः ददाति एव एनं वै भेदकः युध्मः भिनत्ति एव एनं बार्हस्पत्यं सितिपृष्ठमिति सितिपृष्ठम् एति लभेत ग्रामकाम इति ग्रामकामः यः कामयेत पृष्ठं समानानां इति बृहस्पतिः एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव एनं पृष्ठं समानानां करोति ग्रामी एव भवति सितिपृष्ठ इति सितिपृष्ठः भवति ब्रह्मस्वत्यः हि एषः देवतया समृद्ध्या इति समृद्ध्यै पौष्णं श्यामं येति लभेत अन्नकाम इत्यन्नकामः अन्नं वै पूषा पूषणम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै अन्नं प्रेति यच्छति अन्नाद इत्यन्नादः एव भवति श्यामः भवति एतद् वै अन्नस्य रूपं समृद्ध्या इति समृद्ध्यैः मारुतं वृष्णिं येति लभेत अन्नकाम इत्यन्नकामः अन्नं वै मरुतः मरुतः एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै अन्नं प्रेति यच्छन्ति अन्नाद इत्यन्नादः एव भवति वृष्णिः भवति एतद् वै अन्नस्य रूपं समृद्ध्या इति समृद्ध्यैः ऐन्द्रम्। अरुणं येति लभेत इन्द्रियकाम इतीन्द्रिया कामः इन्द्रं एवानेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मिन् इन्द्रियं दधाति इन्द्रियावी एव भवति अरुणः भ्रूमानिति भ्रूमाने भवति एतदेव इन्द्रस्य रूपं समृद्ध्या इति समृद्धिः सावित्रम् उपध्वस्तमित्युपध्वस्तम् एति लभेत सनिकाम इति सनिकामः सविता वै प्रसवानामिति प्रसवानाम् ईशेः सवितारम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै सनिं प्रेति सुवति दानकामा इति दानकामाः अस्मै प्रजा इति प्रजाः भवन्ति उपध्वस्त इत्युपध्वस्तः भवति सावित्रः हि एषः देवतया समृद्ध्या इति समृद्ध्यैः वैश्वदेवमिति वैश्वदेवं महोरूपमिति महोरूपम् एति लभेत अन्नकाम इत्यन्नकामः वैश्वदेवमिति वैश्वदेवं वै अन्नो विश्वान् एव देवान् स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै अन्नो प्रेति यच्छन्ति अन्नाद इत्यन्नादः एव भवति बहुरूप इति बहुरूपः भवति बहुरूपमिति बहुरूपं हि अन्नं समृद्ध्या इति समृद्ध्यैः वैश्वदेवमिति वैश्वदेवं बहुरूपमिति बहुरूपम् एति लभेत ग्रामकाम इति ग्रामकामः वैश्वदेवा इति वैश्वदेवाः वै सजाता इति सजाताः विश्वान् एव देवान् स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै सजातानिति सजातान् प्रेति यच्छन्ति एव भवति बहुरूप इति बहुरूपः भवति बहुदेवत्य इति बहुदेवत्यः हि एषः समृद्ध्या इति समृद्ध्यैः प्राजापत्यमिति प्राजापत्यम् उपरं येति लभेत यस्य अनाज्ञातमित्यनाज्ञातम् इव ज्योगामयेते प्राजापत्य इति प्राजापत्यः वै पुरुषः प्रजापतिरिति प्रजापतिः खलु वै तस्य वेद यस्य अनाज्ञातमित्यनाज्ञातम् इव ज्योगामयति प्रजापतिमिति प्रजापतिः एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव एनं तस्मात् सामात् मुञ्चति तु परः भवति प्राजापत्य इति प्राजापत्यः हि एषः देवतया समृद्ध्या इति समृद्ध्यैः वषट्कार इति वषट्कारः वै गायत्र्यै शिरः अच्छिनते तस्यै रसः परेति अवदते तम् बृहस्पतिः उपेति अगृह्णात् सा श्रुतिपृष्ठेति श्रुतिपृष्ठा वशा अभवत् द्वितीयं परावदति परा अवदते तं मित्रावरुणा विधि मित्रावरुणौ उपेति अगृह्णात् सा द्विरूपेति द्विरूपा वशा अभवत् यः तृतीयः परावदति परा अवदते तं विश्वे देवाः उपेति अगृह्णन् सा बहुरूपेति बहुरूपा वशा अभवत् यः चतुर्थः परावदति परा अवदते सः पृथिवीं प्रेति अविदते तं बृहस्पतिः अभीति अगृह्णात् अस्तु एव अयं भोगाय इति सः उक्षवस इत्युक्षवसः समिति अभवत्। लिख्यते लोहितं परापतदिति परा अपतते रुद्रः उपेति अगृह्णाते सा रौद्री रोहिणी वशा अभवते बार्हस्पत्यां श्रीपृष्ठामिति श्रीपृष्ठां येति लभेत ब्रह्मवर्चसा महिति ब्रह्मवर्चसा कामः बृहस्पतिम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसौ दधाति ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति छन्दसा वै एषः रसः यत् वसा रसः इव खलु वै ब्रह्मवर्चसमिति ब्रह्मवर्चसौ छन्दसाम् एव रसेन रसौ ब्रह्मवर्चसमिति ब्रह्मवर्चसौ अवेति रुन्धे मैत्रावरुणीमिति मैत्रावरुणीं द्विरूपामिति द्विरूपाम् एति लभेत वृष्टिकाम इति वृष्टिकामः मैत्रं वै आह वारुणी रात्रिः अहोरात्राभ्यामित्याहोरात्राभ्यां खलु वै पर्जन्या वर्षति मित्रावरुणामिति मित्रावरुणो एव सेना भागधेयेनेति भागधेयेन उपेति धावति तौ एव अस्मै अहोरात्राभ्यामित्याहोरात्राभ्यां पर्जन्यं वर्षयतः छन्दसां वै एषः रसः यत् वसा रसः इव खलु वै वृष्टिः छन्दसाम् एव रसेन रसं वृष्टिम् अवेति रुन्धेः मैत्रावरुणीमिति मैत्रावरुणीम्। छन्दसां वै एषः रसः यत् वसा रसः इव खलु वै प्रजेति प्राजा छन्दसाम् एव रसेन रसं प्रजामिति प्राजां भवेति रुन्धे वैश्वदेवीमिति वैश्वदेवीं बहुरूपामिति बहुरूपाम् एति लभेत अन्नकाम इत्यन्नकामः वैश्वदेवमिति वैश्वदेवम् वै अन्नं विश्वान् एव देवान् स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै अन्नम् उपेति यच्छन्ति अन्नाद इत्यन्न अरः एव भवति छन्दसां वै एषः रसः यत् वसा रसः इव खलु वै अन्नं छन्दसा एव रसेन रसौ अन्नम् अवेति रुन्धे वैश्वदेवीमिति वैश्वदेवी बहुरूपामिति बहुरूपाम् एति लभेत ग्रामकाम इति ग्रामकामः वैश्वदेवा इति वैश्वदेवाः वै सजाता इति सजाताः विश्वान् एव देवान् स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै सजातानिति सजातानि प्रेति यच्छन्ति ग्रामी एव भवति छन्दसां वै एषः रसः यत् वसा रसः इव खलु वै सजाता इति सजाताः छन्दसाम् एव रसेन रसं प्रजातानिति सजातान् अवेति रुन्धे बार्हस्पत्यम् उक्षवसमित्युक्षवसम् एते लभेत ब्रह्मवर्चसा महिति ब्रह्मवर्चसा कामः बृहस्पतिम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सा एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसौ श्रेयो वसीय आयत्सम्भूतं भूतम् त्रित्रकेतुप्रभानाभान् सम्भाय ज्योतिष्मागस्तेजस्वानादवग्निस्तवन्नभितवन्। शोभनः कल्याणः। Shri Venkatapati Alamelu మంగయును కదిసియున్నారు తమకమున పెండ్లికిని. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని. కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. సూసకాల పేరంటాండ్లు శోభాన పాడరో, సూసకాల పేరంటాండ్లు శోభాన పాడరో. మోసపు दधाति ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति। वसं वै एषः चरति यद् वृक्षावसः इव खलु वै ब्रह्मवर्चसमिति ब्रह्मवर्चसं वसेन एव वसं ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवेति रुन्धेः रौद्रीं रोहिणीं येति लभेत अभिचरन्नित्यभिचरन्ने रुद्राम् एव स्वेन भागधेयेनेति भागधेयेन वेति धावति तस्मै एव एनं येति पृच्छति ताजग आत्युः येति ऋच्छति रोहिणी भवति रौद्रीः एषा देवतया समृद्ध्या इति समृद्धिः स्व्यः यूपः भवति वज्रः वै स्व्यः वज्रम् एव अस्मै प्रेति हरति शरमयमिति शरमयं बर्हिः शृणाति एव एनं वै भीतकः इत्मः भिनत्ति एव एनम् असौ आदित्यः नावीति अरोचत तस्मै देवाः प्रायश्चित्तेन ऐच्छन्ने तस्मै एतां सौरीं श्वेतां वसां येति अलभन्त तया एव अस्मिन् ऋतं ददतो यः ब्रह्मवर्चसकामयति ब्रह्मवर्चसा कामः स्यादेतस्मै एतां सौरीं श्वेतां वसां येति लभेत अमुम् एव आदित्यं स्वेन भागधेयेनेति भागाधेयेन उपेति धावति सः एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसं दधाति ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति बैलवः यूपः भवति असौ वै आदित्यः यतः अजायत ततः बिल्वः उदिति अधिष्ठते स योनिति स योनि एव ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवेति रुन्धेः ब्राह्मणस्पत्यामिति ब्राह्मणः पत्याम् बभ्रुकर्णीमिति बभ्रुकर्णीं येति लभेत अभिचरन्नित्यभिचरन्ने वारुणं दशकपालमिति दशकपालं पुरस्ताः वपेते वरुणेन एव भ्रातृव्यं ग्राहयित्वा ब्रह्मणा शृणुतेः बभ्रुकर्णीति बभ्रुकर्णी भवति एतत् वै ब्रह्मणः रूपं समृद्ध्या इति समृद्धिः स्याः यूपः भवति वज्रः वैश्यः वज्रः एव अस्मै प्रेति हरति शरमयमिति शरमयं बर्हिः शृणाति एव एनं वै भीतकः इद्मः भिनत्ति एव एनं वैष्णवम् वामनं येति लभेत यज्ञः न उपगमेदित्युपगमे एते विष्णुः वै यज्ञः विष्णुः एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सा एव अस्मै यज्ञं वेति यच्छति उपेति एनं यज्ञः नमति वामनः भवति वैष्णवः हि एषः देवतया समृद्ध्या इति समृद्धिः त्वाष्ट्वा वडवं येति लभेत पशुकाम इति पशुकामः त्वष्टाः वै पशूनां मिथुनानां प्रजनयितेति प्रजनयिता त्वष्टारम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै वसून् मिथुनान् प्रेति जनयति प्रजेति प्रजाहि वै एतस्मिन् बसवः प्रविष्टा इति प्रविष्टाः अथ एषः पुमान् सन् बलवः साक्षात् साक्षात् एव प्रजामिति प्रजां पशून् अवेति रुन्धेः मैत्रम् श्वेतां येति लभेत पशुकामयति पशुकामः ग्रामैति सङ्ग्रामे संयत्तयति संयत्तेः समयकामयति समयकामः मित्रम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव एनं मित्रेण समिति नयति यो दीक्षामतिरेजयति सप्ताहं प्रचरन्ति सप्तवैशेषण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे। ॐ। पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति। अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा।